नमस्ते प्रिय प्रेक्षक अत्र मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् नैमित्तिकप्रलयः नाभिकमलात् ब्रह्मणः आविर्भावः इति अष्टमतमदशकस्य 12तमश्लोकः अहमत्र पठामि। सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। अथ श्लोकस्य अस्य पदच्छेदः। सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सः पद्मजन्मा विधिः आविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। अनन्तरं श्लोकस्य अन्वयः। सम्फुल्लपत्रे नितरां विचित्रे भवद्वीर्यधृते तस्मिन् सरोजे स्वयं प्रबुद्धाखिलवेदराशिः सः पद्मजा विधिः आविरासीत्। अथ श्लोकस्य अस्य सारांशः। सम्यक् प्रफुल्ले अद्भुते च तस्मिन् पत्रे भवतः योग ऐश्वर्यैः स्थिते तस्मिन् सरसिजपुष्पे स्वयं प्रकाशितवेदसमूहैः युक्तः पद्मसम्भवः सः ब्रह्मा आविर्बभूव। धन्यवादः।